श्रीवेंकट निवासाय श्रीनिवासाय ते नमः। श्रौत स्मार्त आदिकं कर्म निखिलं येन सूत्रितं तस्मै समस्त वेदार्थ विदे विकनसे नमः। श्रुति स्मृति नदी पूर्णं शास्त्रकल्लोल शंकुलं विष्णुभक्ति युदकं शुद्धं वंदे श्री विकनोर्नवं। श्री गोविंद गोविंद गोविंद। अद्य श्री महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथम पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेंकटाचले श्री श्रीनिवास स्वामिनः दिव्य सन्निधौ कल्याण मंडपे अस्मिन् वर्तमानेन व्यावहारिक चांद्रमानेन प्रभवादि षष्ठी
సంవత్సరాణం మధ్యే శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభదిదౌ శ్రీ శ్రీనివాసస్వామినః ప్రీత్యర్థం మమ గోత్రోద్భవస్య. ఇప్పుడు మీ యొక్క గోత్రం చెప్పుకోవాలి. మీ యొక్క పేరుని, మీ భార్య పేరుని, మీ పిల్లల పేరుని, మీ కుటుంబ సభ్యుల పేరుని సహా కుటుంబంగా చెప్పుకోవాలి. మీ యొక్క కోరికలను ప్రార్థనలు మనసులో స్వామివారికి విన్నవించవలసింది. చెప్పండి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ఇష్టకామ్యార్థ సిద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వకార్య ఆనుకూల్య సిద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామినః కరుణ కటాక్ష వీక్షణ పరిపూర్ణ అనుగ్రహ సిద్ధ్యర్థం లోకక్షేమార్థం శ్రీభూమినీలా సమేతస్య శ్రీ శ్రీనివాసస్వామినః వైవాహిక కళ్యాణోత్సవం శ్రీ వైఖానస దివ్య ఆగమోక్త ప్రకారేణ అహం ఆచార్యముఖేన కారయిష్యే. సర్వం శ్రీ శ్రీనివాసార్పితమస్తు. ఏడుకొండలవాడ వెంకటరమణ గోవింద.
चारातुमानदेषु सरत्सरित्सु परिपूरितेषु अपोमृगण्डं प्रतिपादिष्ये ऋणोमि दत्ताकुं सुचरकुं सुचर्म इदमापच्युवाजपतमाज्यान्ता जान्ततमाजुवाजुपतमाः पूता पूततमा पुण्या पुण्यतमा मेद्या मेद्यतमा अमृतामृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः एते क्षुतं वरुणये सहस्रं यज्ञजाः पाशा विददाः पुरुत्राः तेभ्यो न इन्द्रस्य विदोद विष्णुरिश्वे देव अमुञ्चन्तु मरुदस्वस्य वोम्बो वर्णमावाहजामि प्रचेतसमावाहजामि रक्तामृतमावाहजामि यादस्पतिमावाहजामि वरुणाय नमः इदमासन वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः पुण्यपुष्पैः पूजयामि वरुणाय नमः गुलोपहारं निवेदयामि ताम्बूलं समर्पयामि वरुणाय नमः सर्वोपचारान् समर्पयामि सुप्रीतः सुप्रसन्नो वरदो भवतु वोमाग्नेजोजस्मात् वदामहे त्वा विश्वे जलात्मन्महितो न जम्बो वैराजन्ते सुखदन्निदत्ता प्रैषामदेशो विबुधानामनादिः यामे सत्तान्तनिदान्तदातु वोम्बो विश्वक्षेणमावाहजामि शान्तमावाहजामि हरमावाहजामि अमितमावाहजामि नित्यानपायनमावाहजामि तद्दक्षिणे सूत्रपदेमावाहजामि वामे दिगामावाहजामि विश्वक्षेणाय नमः इदमासनम् विश्वक्षेणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्षेणाय नमः पुण्यपुष्पैः पूजयामि विश्वक्षेणाय नमः शान्ताय नमः हराय नमः अमिताय नमः नित्यानपायिने नमः सूत्रवत्यै नमः विश्वक्षेणाय नमः पुण्यपुष्पैः पूजयामि गुलोपहारं निवेदयामि ताम्बूलं समर्पयामि विश्वक्षेणाय नमः सर्वोपचारान् समर्पयामि सुप्रीतः प्रसन्नो वरदो भवतु भवद्वृणुग्धः सुपुण्याहं करोमि कुरुष्मा स्वस्तितु प्रोक्षितमस्तु अस्तु प्रजापति प्रयतां प्रजापतिः श्यां जन्तुघोराणिशां जन्तुपापानिशां जन्त्वा ईतयः शुभानि वर्तन्तां शुभानि श्यां जन्तुघोराणिशां जन्तुपापानिशां जन्त्वा ईतयः शुभानि वर्तन्तां शुभानि श्यां जन्तुघोराणिशां जन्तुपापानिशां जन्त्वा ईतयः शुभानि वर्तन्तां शुभानि ओं मतो देवावन्तनो यदो विट्टर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रयधानितदेपदं समूढमस्कभागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् विष्णोकर्माणि पुष्कतेदो वृदानि पुष्पसे इन्द्रस्वजुद्धस्तका तद्विष्णोः परमं पदकं तदा पश्यन्ति शौर्यः दिवे वचक्षुरादतं तद्विप्राजो विपण्यवो जाग्रुवागं तस्कमिन्ददे विष्णोर्यत्परमं पदं भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्ये माक्षपर्यजत्राः स्त्रैरङ्गे सुष्ठुभागं तस्तनो बिर्विषेम धैदं विदायुः शतमिन्नशरदो अन्त्यदेवायत्राणश्चक्राचरसन्तनूनां पुत्रा सो यत्र पितरो भवन्ति मानो मध्यानि निषुधा युद्गन्तोः आदितिर्ध्यो हृदितिरन्तरिक्षं मतिर्मातासि पितासि पुत्रः विश्वे देवादितिः पञ्चजनादितिर्जातमतिर्जनित्वं यत्पुण्यन्नक्षत्रं तट्पट्कुर्वेदोपब्जसं यदा वै सूर्योपदेति अधनक्षत्रण्येति यावत् तत्र शौर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् कुर्वेत्कार्ये स्यात् पुण्याः एव कुरुते प्राणानायम्यामस्यां सुपतितो श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकन्वां पुण्यां स्वस्तिं प्रवन्तो क्रमणे स्वस्ति वृद्धिं प्रवन्तो कर्मरुज्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आभोजुट्टामजोपवस्थानवोर्जयदातना महेरणाजतक्षसे योवस्यवदमोरदस्तस्य पातिकतेनः कुशदेरव मातरः तस्मा अरङ्गमामभोजस्यक्तजा यजन्वद आपो जनयदाचनः दिविश्रयस्वान्तरिक्षेदस्वा पृथिव्या सम्भव ब्रह्मवच्च समज ब्रह्मवच्च सायत्वा पवमानस्वर्जनः पवित्रेण विचर्षणिः यः पोदासुमुनातुमा पुनन्तुमा देवजनाः पुनन्तमनवोदया पुनन्त विश्व आयुवः जातवेद पवित्रवदे पवित्रेण पुनाहि मां शुक्रेण देवदीद्यते अग्ने कृत्वा कृतो कुम्भृणो यत्ते पवित्रमुच्यसे अग्ने विततमन्तराः ब्रह्मदेन पुनेमहे उपाभ्यान् देवसवितः पवित्रेण धवेन च वैश्वदेवे पुनदे देव्यागाद यस्य भव्येस्तनवो वेदपृट्टाः तजापदन्तस्य तमाद्येषु वजगुस्यामुपतयोरगेनां वैश्वानरो रश्मिभिर्मा पुनातु वातप्राणेन शिरोमयोभूः द्यावा पृथिवीपयसापयोभिः ऋतावरे यज्ञये मा पुनेतां बृहद्भिस्सवितस्रुभिः वरिजट्टैर्देवमन्मभिः अग्ने दक्षये पुनाहि मां येन देवा पुनदा येनापो दिव्यङ्कसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनेमहे पवमानिर्योऽद्येते समृतकं रसो तस्मै सरस्वते गृहे क्षैरकं सर्पिर्मदोदकं
पावमाने स्मस्तजनेः सुतगायकृतश्च्युतः ऋषभिः संवृतोरजः ब्राह्मणेष्वमृतकं हित येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तुम प्राजापत्यं पवित्र सदोद्यामगुं जरण्मयो तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनेमहे इन्द्रस्सु नेते धामा पुनादो सोमस्वस्यावरुणः समेत्या यमो राजा प्रभिणापि पुनातु मां जातवेदां मोर्जयन्त्या पुनातु तत्संयोरावृणेमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्ति गातुपेक्षितं सन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः प्राच्यां दिशि देवा ऋत्विजो मार्जयन्तां दक्षिणायां दिशि समाजाः पितरो मार्जयन्तां प्रदेच्यां दिशि गृहाः पशवो मार्जयन्ताम् उदीच्यां दिश्या भवोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां दिशि यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्ताम् अदोद्रादरैर्नागेभ्यो मार्जयन्ताम् वास्तोत्पदे प्रजदानि हस्मान् स्वावेशोहनमेवोपमानः हृते न्यूनं प्रदन्नो जुतस्वा सन्नये द्विपदे चञ्चतुष्पदे अमीवः वास्तोत्पदे विश्वरूपाण्याविशन् सकासुते भजेदिनः शुभगुं शुभं वरुणाय नमः विश्वक्षेणाय नमः पुनर्पाद्यर्घ्यं समर्पयामि वरुणाय नमः विश्वक्षेणाय नमः यदा सुखमदास्नानं प्रतिष्ठापयां क्षोभनार्थं क्षेमाय पुनरागमनाय च
राजा ओम भू शेषमावाहयामि नागराजमावाहयामि तत्विरुषमावाहयामि अनन्तमावाहयामि शेषाय नमः इदमासनं शेषाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि शेषाय नमः पुण्यपुष्पैः पूजयामि शेषाय नमः गुलोपहारं निवेदयामि ताम्बूलं समर्पयामि शेषाय नमः सर्वोपचारान् समर्पयामि सुप्रीत सुप्रसन्नो वरदो भवतु ओम स्वस्ति नो मिमीतामश्वावग स्वस्ति देव्यनर्वणः स्वस्ति भूषासुरो ददातु नः स्वस्ति ज्ञावा पृथिवी सुचेतुना स्वस्तजे वायुर्भब्रमामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तजे स्वस्तज आदित्यासो भवन्तु नः विश्वे देवानो अद्य स्वस्तजे वैश्वानरो वसुरग्निः स्वस्तजे देवावत् बृहस्पस्तजे स्वस्ति नो रुद्रपार्त्वं वसः स्वस्ति मित्रावरुणा स्वस्ति भद्रैरेवते स्वस्ति रयेन्द्रश्चाग्निश्च स्वस्ति नो अददे कृते स्वस्ति पन्तामनुचरेम सूर्या चन्द्रमसामिव पुनर्ददाज्ञादासन्तमेमहे स्वस्तिरन्त्राक्षमरिट्टनेमिर्भद्भूतं वायुसं देवतानां ध्रुवन्ते राजावरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं शुभगुं शुभम्
सर्वां संताशीर्वामस्तु इंद्रशुद्धान आगशुद्ध शुद्धाभिरोतिभिः मयि देवान्द्रपरमाय जन्तमयि यासेरस्तु मयि देवहूतिः दैव्याहोदारमण्डपूर्वेरिट्टानुवासुवेराः उद्धन्यमानमस्यामेद्यपात्मानं यजमानस्य हन्तु शिवानः सन्तु पृथिवे तन्नो शाता पृथिवे दोकशाता पोदक्षतनेन सौम्या कृणुद्वगुं रसना होतविगुं तद् तत्सवितुर्वरेण्यं वर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्थण्डिले भूमिमावाहयामि रेखाजा स्कन्दमावाहयामि रेखा गायत्र्याः प्रोक्ष्य तत्सवितुर्वरेण्यं वर्गो देवस्य धीमहि धियो यो न प्रचोदयात् जातवेदो अग्निं गृहीत्वा जातवेदो वनस्य रेदो हिंसदग्निनिश्चदे अग्निमस्पस्तातः समे गर्भादरण्योमजोभूः कृतप्रदेक कृतजो निरग्ने कृतसमिज्ञो कृतमस्यान्नं कृतपृषस्वा सरितो ब्रुवन् कृतं ब्रुवन् सरिजाजक्तदेवान् आजुर्दाग्ने अविशोचिषाणो कृतप्रदेक कृतजो निरेति तत्सवितुर्वरेण्यं वर्गो देवस्य धीमहि द्विजो यो न प्रचोदयात् अतितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुव ओं ब्रह्मजज्ञानं प्रथमं पुरस्तात् मदस्सुरचो वेन आवह स बुद्धिया उपमास्कविष्टा सतस्तजोनिमतस्विवः ओं भू ब्रह्माणमावाहयामि प्रजापतिमावाहयामि हिरण्यगर्भमावाहयामि पितामहमावाहयामि ब्रह्मणे नमः इदमासन सोमो धेनुगुं सोमोर्वन्तमाशुगुं सोमो वीरङ्कर्मण्यं ददातु साधन्यं विदत्यगुं सुपेजं विदुश्रवणं यो ददास्मै ओं भू सोममावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमाय नमः इदमासनं ब्रह्मसोमाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि ब्रह्मसोमाय नमः पुण्यपुष्पैः पूजयामि ब्रह्मसोमाय नमः गुलोपहारं निवेदयामि ताम्बूलं समर्पयामि ब्रह्मसोमाय नमः सर्वोपचारान् समर्पयामि सुप्रीतः सुप्रसन्नो वरदो भवतु ब्रह्मन् प्रोक्षिष्यामि सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवता वर्तयित्वन्नागत्य पृष्ठेजमानोऽस्तु सप्तऋषीणागं सुकृतां यत्र लोक तत्रैवज्ञं यजमानं च देहि ओं प्रोक्ष्य पात्रादाधावमादाय पवित्रे स्तो वैष्णवे स्तो जज्ञजे स्तो वाजभूते स्तो विष्णो मनसा भूते स्तो जज्ञस्य पावने स्तः दिवेत्वा अन्तरिक्षायत्वा पृथिव्यैत्वा पोषायत्वा स्वाहा देवेभ्यः आदित्यव्यञ्जनमसि पश्चिमतो विष्णोस्तु पोषे दक्षिणतो विष्णोस्तु पोषे उत्तरतो विष्णोस्तु पोषे प्राच्या विष्णोस्तु पोषे श्रुतासे कृतासे ध्रुवासे तरुणासे विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यापिनारायणमावाहयामि ब्रह्मं प्रणेष्यामि जमानवाचं यच्च सोम प्रणेष्यामि जमानवाचं यच्च प्रणयज्ञं देवता वर्तयित्वन्नागत्य पृष्ठेजमानोऽस्तु सप्तऋषीणागं सुकृतां यत्र तत्रैवज्ञं यजमानं च देहि ओं प्रणय कोवो जनत्वो जनत्वो सब्जशन्तान् द्विषः पात्राणि देवयज्ञायै सब्जशन्तान् द्विषः पात्राणि देवयज्ञायै दक्षिणप्रदौ ब्राह्मेण तीर्थेन दक्षिणप्रदौ ब्राह्मेण तीर्थेन प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निसोममावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि वसूनावाहयामि मरुतानावाहयामि रुद्रानावाहयामि अपोपस्पृश्य श्रीविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनमावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोममावाहयामि औपासनयज्ञमावाहयामि यज्ञविश्वान् देवानावाहयामि सर्वदेवानावाहयामि आद्यभागे प्रजापतिजुष्टनिर्वपामि इन्द्राजुष्टनिर्वपामि अग्नेजुष्टनिर्वपामि सोमाजुष्टनिर्वपामि अग्नेजुष्टनिर्वपामि सोमाजुष्टनिर्वपामि अग्निसोमाभ्यागुष्टनिर्वपामि प्रजापतिजुष्टनिर्वपामि ब्रह्मणेजुष्टनिर्वपामि वसुभ्योजुष्टनिर्वपामि मरुभ्योजुष्टनिर्वपामि रुद्रेभ्योजुष्टनिर्वपामि अपोपस्पृश्य विष्णवेजुष्टनिर्वपामि बृहस्पतिजुष्टनिर्वपामि मित्राजुष्टनिर्वपामि वरुणाजुष्टनिर्वपामि आदित्येभ्योजुष्टनिर्वपामि अस्मिभ्यागुष्टनिर्वपामि पूष्णेजुष्टनिर्वपामि कक्षाजुष्टनिर्वपामि कक्षदेवतसोमाजुष्टनिर्वपामि औपासनज्ञाजुष्टनिर्वपामि यज्ञदेविश्वेभ्यो देवेभ्योजुष्टनिर्वपामि सर्वदेवेभ्योजुष्टनिर्वपामि आद्यं तु प्रतिष्ठयामि चिरंद्र प्रतिष्ठयामि अग्ने ज्योतिरसे समिधसे स्वाहा अमृतृणमसि वा ऋणमसि अंतरितकं रक्ष अंतरिता आराधयः प्रत्युष्टकं रक्ष प्रत्युष्ट आराधयः चिक्वति स्वा पुनात् प्रत्यद्रेण पवित्रेण मस सूर्यस्य रश्मिभिः स्वाहा वाक्पति स्वा पुनात् प्रत्यद्रेण पवित्रेण मस सूर्यस्य रश्मिभिः स्वाहा देवस्वा पुनात् प्रत्यद्रेण पवित्रेण मस सूर्यस्य रश्मिभिः स्वाहा कलसं पूर्णा समितो गृहीत्वा
मूलाक्रियाकृतं स्पर्शयित्वा अभ्यर्च अक्षत आध्य चरुभिः इंद्राय नमः अग्नये नमः यमाय नमः निरुदये नमः वरुणाय नमः वाजवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सहोदसे नमः अजराप्रे नमः विसर्पणे नमः अग्निपुरुषाय नमः अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसुव ब्रह्मन् सोमुक्तमादास्वा आदस्वा समेत जस्वाहा आकार मुहूर्त मुहूर्तोस्तु परिधीन स्पृष्ट्वा वाजब्जादाग्नेय अंतम प्रजापतये स्वाहा नैऋत्यादिशान अंतम इंद्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्नि सोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा वसुभ्य स्वाहा मुरुभ्य स्वाहा रुद्रेभ्य स्वाहा अभोपस्पृश्य श्रीविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अश्विभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवत सोमाय स्वाहा औपासनज्ञाय स्वाहा यज्ञदेवेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा चरुण सावित्रा गृहीत्वा ओम भू स्वाहा ओम भुव स्वाहा ओगुं सुव स्वाहा ओम भूर्भुवस्सुव स्वाहा अतिथेन्वमग्गुस्ताः अनुमतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवसवित प्रासामीः प्राणानायम्यामस्यां सुपतिदौ श्री श्रीवादस्वामिनः वैवाहिकोत्सकन्माङ्गम् औपासनाख्यो मन्त्रलोपे क्रियालोपे द्रव्यलोपे कालोपर्यासे करोपर्यासे न्यूनाद्रक्षद्रवदोष प्रायश्चित्तार्थम् अतो देवादिवट्टों होष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसुव वों मतो देवावन्तरो यदा विट्टर्विचक्रमे पृथिव्या सप्तधाम विस्वाहा इदं विट्टर्विचक्रमे त्रेधानतदे पदं समूढमस्यमागुं सुरे स्वाहा त्रीणि पदाविचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पस्कतयतो व्रतानि पस्पसे इन्द्रसंयुज्यस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति शौर्यः दिवि वदक्षुरादग्गुस्वाहा तद्विप्रासो विपञ्चमोजा कृमागुं तस्कमिन्दते विष्णोर्गत् परमं पदग्गुस्वाहा ओं भू स्वाहा ओं भुव स्वाहा ओगुं सुव स्वाहा ओं भूर्भुवस्सुव स्वाहा अतिथेन्वमग्गुस्तानुमतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवसवित प्रासामीः దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొకాలు చూచేరొకరొకరు కన్నుల నిద్దురదీరా గగ్గన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు పన్నీరందియరే పావడలు నందియరే పన్నీరందియరే పావడలు నందియరే గన్నల కాళాంజి దగ్గర బట్టరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే
నవ్వుకుంటా నంటున లేచి కూచుండి ఒగి కురులు దిద్దేరు ఒకరొకరు. నగవులు నగుకుంటా నంటున లేచి కూచుండి ఒగి కురులు దిద్దేరు ఒకరొకరు. తగనత్తాలు చూపరే తతితో బాగాలియరే తగనత్తాలు చూపరే తతితో బాగాలియరే మొగరు దేర కస్తూరి ఉండలియరే. దేవుడు దేవియునదే తెరదీయరే. పూల దండలు తీసి పువ్వులియరే. విద్య కాగిలించుకుంటా ప్రియములే ఆడుకుంటా ఒగ్గిరి రతులకును ఒకరొకరు. బిక్కి కాగిలించుకుంటా ప్రియములే ఆడుకుంటా ఒక్కిరి రతులకును ఒకరొకరు. అగ్గమై శ్రీ వెంకటేశుడల మేలు మంగాగుడి అగ్గమై శ్రీ మస్మదాచార్యపర్యంతాం వందే గురుపరంపరాం. అత భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అచింత్యాత్ పరిమితశక్త్యా ప్రియమాణస్య మహాజలోకస్య మధ్యే పరిభ్ర सप्तावरुणैरावृते अस्मिन् महत् ब्रह्माण्डे आधारशक्ति श्रीवराह कूर्मानन्ताष्ट दिग्गजो प्रप्रतिष्ठितान् अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानां मूर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानामधोभागे महानानाजमानस्य फणिराजश्चेजस्य सहस्रवराफणिमण्डलमण्डिते ऐरावतपुण्डरीकवामन कुमुदाञ्जनपुष्पदन्त सार्वभौम अष्टदिग्दण्डि शुण्डाद्दण्डोद्दम्बिते अमरावते तेजोवते संयमनिरक्षोवते सिन्धुमते गन्धवत्यलकावते जशोवते त्वट्टदेवपुरे विराजिते इन्द्राग्निमुनिरुतिवरुणवायुकुबेर ईशानाख्य अष्टलोकपालकपरिपालिते लोकान् लोकाञ्चलवलयिते लवणेक्षुरासर्पिरदक्षेरशुद्धोदकाख्य सप्तार्णपरिवृते जम्बू प्लक्षकुचक्रौञ्च शाकशाल्मणि पुष्कराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलयमदृक्षदिञ्जपारिजात्राख्य सप्तकुलपर्वतविराजिते भारतकिं पुरुष हरिरावस्मकेतुबाल हिरण्यकरमणकुकुरवर्षाख्यमवृषाणां मध्ये भरतवर्षे भरतखण्डे महासरोरुहाकार पञ्चाशत्कोटि योजनविस्तीर्ण भूमण्डले लक्षयोजनविस्तीर्ण जम्बूद्वीपे दण्डकारुण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ते कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे कृष्णाकावेर्योर्मध्यप्रदेशे आदिवराहक्षेत्रे वेङ्कटाचले सकलदेवता सन्निधौ सकलजगत्त्रष्टुः प्रार्थयज्विवनो ब्रह्मणो द्वितीयपरार्धे प्रथमवर्षे प्रथमपक्षे प्रथमे हनि द्वितीयायामे इह जन्मनि च एतक्षणपर्यन्तं बाल्ययौवनकौमारवार्धकेषु रहसि प्रकाशे च आवृत्तनावृत्तमहापातकादि समस्तु दुर्दक्षजार्धं दतपूर्वेषां दशापरेषां मद्वंश्यानां मातृवंश्यानां सर्वेषां पितॄणां च कुम्भे पाकलोकितदामादिपसङ्गातः कालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः वृत्ते स्थले सूर्यमण्डलपर्यन्तम् आमोद ब्रह्मोद संहोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्यमिति चतुर्विधमोक्षफलसिद्ध्यर्थं श्रीलक्ष्मीनारायणप्रीत्यर्थं भृगुमरीचत्रकस्यवादिभिः कोटिचातुर्लक्षप्रणानेन दिव्यवैदिकविधानेन नानाविधशास्त्रोक्तमार्गेण वेदोक्तप्रकारेण विकलसोक्तप्रकारेण
हेमाद्रकन्यादानफलावाप्त्यर्थं कन्यादानं करिष्ये। अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणकगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रशार्ङ्गगोमोदकी नन्दकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैकानसभगवत्यास्त्रोक्तमार्गेण आङ्गेन च भारस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य पञ्चविधव्योः प्रवर्तमानस्य परतत्विभवव्योऽन्तर्यामि अर्चावतारस्वरूपस्य श्रीमहाविष्णोः परब्रह्मणो नत्रे आङ्गेन च भारस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिस्वकीयमानस्य त्रिगुणात्मकस्य त्रिज्ञोक्षादिवशात् उत्पस्ततलयकारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गेन च भारस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवता निकुटमकुटमनिगण विजृंभित पादारविन्दस्य श्रीमहाविष्णोः आदिनारायण शर्मणः पुत्राय आङ्गेन च भारस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केजोर दिव्याभरणभूषिताय दिव्यकौस्तुभालङ्कृताय दिव्यपीताम्बरधराय दिव्यमाल्योशोभिताय प्रपन्नपारिजाताय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्यात्मकनित्ययौवन स्वभावलावण्यतेजोरत्नाकराय अखिलजागाध्यायिनो अखिललोकपवित्रगोत्राय श्रवणनक्षत्रे मकर्रासो जाताय श्री श्रीनिवासस्वामी परब्रह्मणे वराय ऋग्यजुष्यामादर्वण सकल वेदाध्यायिने भार्गवत्योनोप्नम और्वैन्दल पञ्चारुषेय प्रवरान्वित भार्गवस गोत्रोद्भवे सर्वालङ्कारवदे सुराङ्गना संसेवित पाधारविन्दां श्री महाविष्णोः वक्षस्थल निवासिने आनन्दगुणात्मिकां मूलप्रकृतिरूपां उत्तरफल्गुनी नक्षत्रे कन्यारासो जाताम् इमां श्रीदेवी नाम्नीं कन्यां वृणीमहे वृणीत्वं दास्यामि ऋग्यजुष्यामादर्वण सकल वेदाध्यायिनीं कास्यपावत्सारणैर्ध्रुवत्रयारुषेय प्रवरान्वित काश्यपस गोत्रोद्भवीं सर्वालङ्कारवतीं सुराङ्गना संसेवित पाधारविन्दां श्री महाविष्णोः अत्यन्त मनोहरीं अत्यन्त सौन्दर्यवतीं रेवती नक्षत्रे मीनरासो जातां कश्यप प्रजापते संकल्पतनयाम् इमां भूदेवी नाम्नीं कन्यां वृणीमहे वृणीत्वं दास्यामि कन्यां कनकसम्पन्नां कनकाभरणैर्युधां दास्यामिष्टवेदुभ्यं ब्रह्मलोकचिकेशये कन्यां संकृतां साध्वीं सुशीलाय सुमेधसे प्रयदोहं प्रयत्यामि धर्मकामार्थसिद्धये विश्वम्भरा सर्वभूता साक्षिण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तस्तु मुहूर्तोऽस्तु सुप्रदिष्टितमस्तु शुभगुं शुभम्
प्रजापतिः सोमगुं राजानमुसृजत त्वन्द्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अतः सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे कंठे बध्नानि सुभगे त्वन्देव शरदां सदा श्रीदेव्यै नमः माङ्गल्यधारणं करोमि। माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे कंठे बध्नानि सुभगे त्वन्देव शरदां सदा भूदेव्यै नमः माङ्गल्यधारणं करोमि। मांगल्यधारण मुहूर्तस्तु मुहूर्तोस्तु सुप्रदिष्टितमस्तु शुभगुं शुभ। సకల లోకేశ్వరులు సరుసచేకునువాడు అకలంకముగ పుష్పయాగంబు సకల లోకేశ్వరులు సరుసచేకునువాడు అకలంకముగ పుష్పయాగంబు సకల లోకేశ్వరులు సరుసచేకునువాడు అకలంకముగ పుష్పయాగంబు అకలంకముగ పుష్పయాగంబు పుష్పములతో వేద ఘోషములతో అవల తిరువాముడియు అంగనల ఆటతో వివిధ పుష్పములతో వేద ఘోషములతో అవల తిరువాముడియు అంగనల ఆటతో కవి వందినుతులతో కమ్మ పూజలతోడ నవధరించి పుష్పయాగంబు కవి వందినుతులతో కమ్మ పూజలతోడ నవధరించి పుష్పయాగంబు సకల లోకేశ్వరులు సరుసచేకునువాడు అకలంకముగ పుష్పయాగంబు అకలంకముగ పుష్పయాగంబు పుటారతుల ఘన చందనముతోడ తెప్పల ధూపముల తిరువంది కాపుతో కప్పుర పుటారతుల ఘన చందనముతోడ తెప్పల ధూపముల తిరువంది కాపుతో మొక్కు పణ్యారములు మొగి పెక్కువగలతో అప్పడంది పుష్పయాగంబు పణ్యారములు మొగి పెక్కువగలతో అప్పడంది పుష్పయాగంబు సకల లోకేశ్వరులు సరుసచేకునువాడు అకలంకముగ श्री श्रीनिवासस्वामिनः वैवाहिकोच्चकर्माङ्गमोपासनाख्यौ लाजहोमं करिष्ये अतिथेन मन्यस्मा नमतेन मन्यस्मा सरस्वतेन मन्यस्मा देवदविदप्रसुमा इमान् लाजानमित्यभिकार्य इमां लाजानावपामि समुद्रकरणान् मम तुभ्यं च संवदनात् तदग्निरनुमन्यताम् यन्नाद्रुपप्रोदेज्ञौ लाजानावपन्ते दीर्घायुरस्तु मे पदिरे दन्तां ज्ञातजो मम स्वाहा। इमां लाजानावपामि समुद्रकरणान् मम तुभ्यं च संवदनात् तदग्निरनुमन्यताम्
यन्नाद्रुवब्रोदेज्ञो राजानावपन्ते दीर्घायुरस्तु मे पदरे दन्धा ज्ञातयो मम स्वाहा इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यन्त संवदनात् तदग्निरनुमन्यताम् यन्नाद्रुवब्रोदेज्ञो लाजानावपन्ते दीर्घायुरस्तु मे पदरे दन्तां ज्ञातयो मम स्वाहा ओम भूस्वाह ओम भवस्वाह ओम सुवस्वाह ओम भूर्भुवस्वाह अदितेन्व मग्गुस्तानमदेन्व मग्गुस्ताः सरस्वतेन्व मग्गुस्ताः देवदविद प्रासामीः प्राणानायं यामस्यां सुपदिदौ श्री श्रीनिवासस्वामिनः वैवागोचकन्माङ्गम् उपासनाख्यो सर्वदोष प्रायश्चित्तार्थम् अतो देवादिविष्णुं मोक्ष्ये अदितेन मन्यस्मानमदेन मन्यस्मा सरस्वतेन मन्यस्मा देवदविद प्रसुवा ओम मतो देवावन्तनो यतो विट्टर्विदक्रमे पृथिव्या सप्तधाम विस्माः इदं विट्टर्विदक्रमे त्रेधानतदेपद समोढमस्यमागुं सुरे स्वाहा त्रीणि पदा विचक्रमे विट्टर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णो कर्माणि पस्कतयतो व्रतानि पस्पसे इन्द्रत्वयुज्जस्सका स्वाहा तद्विष्णो परमं पदकं तदा पश्यन्तशौर्यः दिवे वचक्षुरादितक्कु स्वाहा तद्विप्रासो विपञ्चमोजाक्रमागुं सस्कमिन्ददे विष्णोर्यत् परमं पदक्कु स्वाहा ओम भूस्वाहा भुवस्वाहा सुवस्वाहा ओम भूर्भुवस्वः स्वाहा अततेन्व मग्गुस्ताः हनुमतेन्व मग्गुस्ताः सरस्वतेन्व मग्गुस्ताः देवविद प्रासावेः प्राणानायम्याम् अस्यां सुपदिदौ श्री श्रीनिवासस्वामिनः वैवागोचकन्माङ्गमोपासनाख्यो उपरिट्टादन्त होमं करिष्ये अततेन मन्यस्मा नमतेन मन्यस्मा सरस्वतेन मन्यस्मा देवदविद प्रसुमा विदस्य कर्मणोत्तरीनिजं यद्वान्योन्मिहाकरम् अग्निस्तत्प्रतिकुट् विद्वान् सर्वज्ञ सुगतं करोतु स्वाहा अग्नये सुष्टहृदा उदयिनां कामानाकुन्तमुद्रे त्रये स्वाहा अग्नये स्वाहा अग्नेनादाय स्वाहा अग्नेनपतये स्वाहा प्रजापतये स्वाहा विश्वेभ्यो देवेभ्यो स्वाहा सर्वेभ्यो सर्वदाभ्यो स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं दैवतमुष्मै स्वाहा अग्नये सुष्टकृते स्वाहा वास्तुपते नमो वास्तुपतये स्वाहा यन्म आत्माभूदग्निस्तत् पुनरागः जातवे दामचर्षणि स्वाहा पुनरग्निश्चक्षुरदात् पुनरेन्द्रो बृहस्पतिः पुनर्मे माहिमा चक्रादित्यमक्षो स्वाहा विष्णेभ्य स्वाहा वसणनिष्ठेभ्य स्वाहा विष्णुत्यै स्वाहा विष्कृत्यै स्वाहा दौराद्यै स्वाहा दैवीभ्य स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा एदोर्ष्येदसे महि स्वाहा समिदसे तेजोसे तेजोमयदे स्वाहा यमस्य देम मृत्योर्भोबाहि स्वाहा सोमस्य देम चित्तं मे बाहि स्वाहा वाजोर्दिमहि प्राणान् मे बाहि स्वाहा ब्रह्मणोदिमहि बुद्धिं मे बाहि स्वाहा सप्तदे अग्ने समिद सप्तजिह्वा सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्रः सप्तधात्वा यन्त सप्तयोनिर्रात्मनस्वा कृते न स्वाहा अग्निर्भक्तगुस्वाहा वेदर्भक्तगुस्वा जोर्भक्तगुस्वाहा अग्निर्झेन्नं वेदिर्झेन्नं जोर्झेन्नं पृथिवीझेन्नं गोषद्व सप्तचेवजेन्नगुस्वाहा ऋतदान विद्मा अनट्टभृतेन पूर्णबाहुदञ्जोमि मनसा प्रजापतये स्वाहा आद्यशेषम् इन्द्राजजहोमि स्वाहा अग्निसुप्यतो वेदसुप्यतो दोषुप्यतो पृथ्वीसुप्यतो ब्रह्माद्या सुप्यन्ताम् मदेन्व सरस्वतेन्व मग्गुस्ताः देवदविद प्रासावीः आवाह्य देवताभ्यो नमः यदा सुखपदास्थानं प्रतिष्ठापयामि क्षोभनार्थं क्षेमाय पुनरागमनाय च पवित्रमज पवित्रमे भोजास्माः सर्वमे भोजास्मा अक्षतमक्षित्ये जुहोमि अक्षतमामे श्रेष्ठां प्राच्यां दक्षिणायाम् उदराजाम् उदीञ्चाम् ऊर्ध्वाजाम् अधराजाम् आर्जयन्तां पश्चिमतः परजमपनया आप्यायन्तामिति जुहोति
भूतिस्मातेर्लभते नित्यगुं सर्वयज्ञकृतं भवेत् अग्निर्मारुतजोर्भूतिः प्रजाजुषं देवानां प्रजाजुषं तन्मे अस्तु प्रजाजुषो भूतिस्मातेर्लभते नित्यगुं सर्वयज्ञकृतं भवेत् अग्निर्मारुतजोर्भूतिः आदित्यः सोमो नमः त्रजाजुषं जमदग्ने कश्यपत्यत्रजाजुषं यद्देवानां त्रजाजुषं तन्मे त्रजाजुषं दीर्घायुत्वाज बलाज सताज सदञ्च वर्चषे त्रजाजुषं वापोजिष्ठामुजोपवस्थानवोर्जे ददातन महेरणाजरिक्षे योवस्यवदमोरधस्तस्य बाधयते अनः उषधेन वमातरः तस्मा मंत्रहीनं क्रियाहीनं भक्तिहीनं कृतासनात् कृतं मया देव परिपूर्णस्वदच्च वै प्रायश्चित्तानि शेषान् होमकर्माणि वै तानि शेषानि शेषेण श्रीकृष्णास्मरणं पदं कायेन वाचा मनसेन्द्रिय वा बुद्धात्मना वा प्रकृते स्वभावात् करोमि यत्तच्चकलं परस्मै श्रीमन्नारायणाय समर्पयामि ब्रह्मणे नमः सोमाय नमः पुनर्पाद्यर्घ्यं समर्पयामि ब्रह्मणे नमः सोमाय नमः यदास्कमदास्नानं प्रतिष्ठापयामि क्षोभनार्थं क्षेमाय पुनरागमनाय च अग्निपुरुषाय नमः गुणोपहार निवेदयामि आद्योपहारं समर्पयामि तत्सब्रह्मार्पितमस्तु सर्वं श्रीभूमिनीला समेत श्री श्रीनिवासार्पितमस्तु।
తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ